नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। उपेन्द्रो वामनः प्रांशुः अमोघः शुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः। एवं श्लोकः गच्छति। प्रांशुः अमोघः इत्यादि चर्चितम्। अमोघः यः मोघः नास्ति, व्यर्थं नास्ति, यस्य कृतिः व्यर्थं न भवति इति अमोघः। शुचिः इति विषये पश्यामः अद्य। शुचिः ऊर्जितः। ऊर्जितः इति शब्दस्य अनन्तरं शब्दम् अधुना शुचिः इति। बाल्यादारभ्य विद्यालयेषु शृणुमः, गृहे शृणुमः शुचित्वं शुचित्वं शुचित्वम् इति। शुद्धिः, क्लीन्लीनेस् इति सर्वदा बोधयन्ति। कुत्र कुत्र शुचित्वं बोधयन्ति, यथा बाल्यादारभ्य यदा वयम् अस्माकं शय्यायां मलमूत्रविसर्जनं कुर्मः तदा आरभ्य शुचित्वं शुचित्वम् इति मातापितरौ वदतः। तदर्थं शुचित्वार्थं बहु प्रयासः क्रियते। नित्यं गृहशुचिः कर्तव्यः, प्रातः सायङ्काले च। पुनः यदा किमपि गृहं प्रविशामः तत्र अशुद्धवस्तूनि दृश्यन्ते चेत् किं भवति? मनोधर्मः अस्तव्यस्तः भवति। अतः शुद्धं भवेत्। गृहस्य भित्तयः, भित्ति, वाल्स् बहु वर्णरञ्जितं भवेत्। तत्र कलर् डिम् भवति अथवा कलर् फेड् जायते अथवा एतादृशं न भवेत्। गृहे तत्र ज्वलितवस्तूनि न दृश्येत। जला हुआ पदार्थ जैसा नहीं दिखना है। यथा बहवः तत्र वदन्ति बहूनि तत्र शुचिविषये। पुनः भारतस्य विषये आयाति स्वच्छ भारत अभियानम् इत्यपि चलति। सर्वेपि नित्यं शौचं शुचिमाचर्तुं प्रयासं कुर्वन्ति। यथा प्रातः उत्थाय मुखप्रक्षालनादारभ्य मलमूत्रविसर्जनादि अपि शुचिः अस्ति। अतः एव शौचालयम् इति उच्यते। यत्र शुद्धाः भूत्वा शुचिर्भूत्वा वयं बहिरागच्छामः तत्तु शौचालयम् इति। तत्रापि शुचिः, तस्यापि शुचित्वम् अपेक्षते, शौचालयस्यापि शुचित्वम् अपेक्षते। पुनः प्रकृति शुद्धं भवेत्, वायुः शुद्धः भवेत्, जलं शुद्धं भवेत्। एवमेवं तत् सर्वत्र शुद्धिः शुद्धिः शुचिः शुचिः इति। किमपि कार्यं कुर्मः, हस्तः शुद्धः भवेत्। यदा वैद्याः ऑपरेशन् इत्यादि कुर्वन्ति तर्हि शुचिः इति बहु ध्यानं प्रयच्छन्ति तद्विषये। ग्लौस् इत्यादि धारणं कृत्वा किञ्चिदपि अल्पमपि जीवं बैक्टीरिया किमपि नागच्छेत् इति प्रयासः चलति तत्र। भोजनकाले यः भोजनं करोति सः धान्यादि शुद्धिं करोति। धान्यादि शुद्धिं कृत्वा भोजनं पाचयति। यदा बहिष्ठात् किमपि शाखानि आनयामः, बाहर से शाखाएं लाते हैं, अन्ये अन्ये जनाः तेषाम् उच्छिष्टादिकं तस्य स्पर्शं कुर्वन्ति। अतः अथवा अन्येषां सर्वेषां स्पर्शः भवति इति कारणात् तत्र शाखाः स्वच्छं कृत्वा गृहे स्थापनीयम् इति वदन्ति। शाखाओं को स्वच्छ करके रखना होगा। एवं तत्र शुचिः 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 इति सर्वदा शृणुमः।
वस्त्रं शुद्धं करोतु शुद्धं वस्त्रं धरतु, अथवा वस्त्रं शुद्धं नास्ति, अत्र बहवः तत्र अन्य वर्णाः सन्ति, तेषां लेपः अस्ति, अशुद्धवस्त्राणि सन्ति इति वदन्ति। किमपि नूतनं वस्तु अपेक्षते चेत् अस्मभ्यं शुद्धम अपेक्षते, कुछ नया कुछ चाहिए तो वह शुद्ध ही चाहिए। यदि शुद्धमस्ति तद्विषये आकर्षणं भवति। किमपि सैकल् द्वयमस्ति, तत्र एकं सैकल् बहु उपयुक्तमस्ति, बहु मजबूत् स्थूलमस्ति, बहु सम्यक् तस्य बलमस्ति, किन्तु द्रष्टुं किञ्चित् किञ्चित् मृत्तिकाया आवृतमस्ति, तस्य पार्श्वे एव तादृशम् अन्यदस्ति, तत्र मृत्तिका नास्ति, थोड़ा भी मिट्टी नहीं लगा, तर्हि वयं तदेव स्वीकुर्मः, शुद्धमेव अपेक्षते इति। अथवा शुद्धं किमपि भवनं प्रविशामः चेत् मनः किञ्चित् विशिष्टं, किञ्चित् एवं भासते, विशिष्टम् इति भासते। तर्हि एवं शुद्धिः इति विषये एतावद् वयं जानीमः शुचिः इति विषये। तर्हि भारतीयं चिन्तनं किमस्ति शुचिः इति विषये? यथा इतोपि अग्रिम स्टेप मध्ये गच्छामः चेत् मनःशुचिः इत्यपि एकं वदामः। मन शुद्ध होना, अस्माकं मनः शुद्धः भवेत् इति, तत्र शुचिः इति उच्यते। एकवारं भाष्ये पश्यामः शुचिः इति विषये किम् उच्यते। विष्णोः सहस्रनामसु एकमस्ति शुचिः इति, एक नाम है, मतलब शुचि मतलब कौन है, शुद्धि इत्युक्ते परमात्मा एव, साक्षात् तस्यैव नाम। एकवारं भाष्ये पश्यामि किमस्ति इति। हाँ, पावनवत्वात् शुचिः, अस्य स्पर्शश्च महान् शुचिः इति मंत्र वर्णा, मंत्रेषु एवमस्ति, इसका स्पर्श ही महान शुद्धि है इत्येवं बालप्रकर्षशालित्वात् ऊर्जितः अस्ति। अधुना शुचिः इति विषये केवलम् एतावदस्ति। एकवारं कोशे पश्यामि, कोश में देखता हूँ, डिक्शनरीज में कहाँ कहाँ क्या क्या दिया गया है। शुचि, इत्युक्ते शुचिः इति विषये सर्वेषामपि आकर्षणम् अवश्यं भवति। पुनः शुद्धिः नाम कः इत्यपि चिन्तनीयम्। अधुना अस्माकं शुचित्वं किमस्ति, कीटादि अस्माकं समीपे न भवेत्। अलग अलग कीटा हमारे पास नहीं होना चाहिए, किंतु ते कीटाः पृथिव्यां भवेयुः, वह कीट पृथ्वी में होना चाहिए, किंतु हमारे आसपास नहीं होना चाहिए, अस्माकं समीपे न भवितव्यम्, तत्तु दूरे भवितव्यम् कीटादिकं। तर्हि अस्माकं शुचिः एतादृशी, कीटानां कृते यद् अस्माकं त्याज्यं तदेव तेषां शुचित्वं। हमारे लिए जो त्याज्य है उनके लिए वही घर है, तदेव तेषां शुचित्वम् अस्ति। अतः शुचिः इति शब्दः पुल्लिङ्गे, स्त्रीलिङ्गे, नपुंसकलिङ्गे च अस्ति। तीनों लिंग में भी शुचिः इति स्त्रीलिङ्गे अपि शब्दः शुचिः, शुचि, शुचयः, शुचिः। पुनः शुचिः इति त्रिषु लिङ्गेषु अपि अस्ति। आदौ शुच्यति अनेन इति शुचिः, इसके द्वारा स्वच्छ होता है एवं शुचि। अग्निः इति शुचिः इति शब्दस्य अर्थः एकः अस्ति। अग्नि को भी शुचि कहते हैं। अग्निः एव सर्वं शोधयति खलु। सामान्यतया जलं भवतु, पृथिव्याम् अशुद्धं जलं सर्वत्र भवति। किं पान शुद्धं जलम् इति कस्य कृते वदामः? शुद्ध जल उसको इसी को कह सकते हैं ना। किम यत् पातुम योग्यम भवति, पीने के लिए जो योग्य है वही शुद्ध जल है। अथवा समुद्र जीवाः जीवितुम योग्यमस्ति चेत् तत् शुद्ध जलम। समुद्र जीव जीने के लिए योग्य है तो वह शुद्ध जल है।
यथा यद अनुकूलं तदर्थम यद अपेक्षते तत्सर्वम अस्ति चेत शुद्धम। शुद्धि का मतलब क्या है? जो अनुकूलता होना चाहिए तेन तदा एव शुद्धम् इति। यथा शुद्धं जलम् इति पातुं योग्यं शुद्धं जलम् इति वयं स्वीकुर्मः। तत् कथं लभ्यते? अग्निना एव लभ्यते खलु। अग्नि से ही मिलता है। अग्नि ही एव तत्र सर्वत्र कीचड़ हो या किसी ने तत्र कोऽपि नदी जले तत्र कति जनाः किं किं कुर्वन्ति वयं न जानीमः। अथवा मृत्तिका किमपि भवतु तत्र अशुद्धं बहु तत्र भवति प्रकृतिमण्डले। तत् सर्वम् अशुद्धिं स्वीकृत्य उपरि स्वीकृत्य सः किं करोति? तस्यैव उपयोगं तत्र वयं कुर्मः। यद् अशुद्धमस्ति कश्चन प्राणिः किमपि तत्र शरीरात् मूत्रविसर्जनद्वारा निष्कासयति जलम्, अथवा अत्र तत्र कीचड् मध्ये जलं भवति, लवणमिश्रितं समुद्रजलं भवति। वृष्टिकाले यत् कीचड् भवति तत् सर्वम् अस्ति। सर्वं सूर्यप्रकाशः स्वीकृत्य शुद्धं करोति। तर्हि शुचिः इति शब्दः अग्निः, अग्नि को शुचि शब्द को कहा गया है। पुनः अग्नि ही सर्वं लयं करोति, सब कुछ लय करके किंचित नूतनं तत्र कर्तुं सः समर्थः अस्ति। अ, दुष्टं लयं कृत्वा शिष्टम् उत्तमं ददाति इति अपि अस्ति अग्नेः वैशिष्ट्यं। तर्हि अग्निः शुचिः इति। परमात्मनः कृते अग्निः इत्यपि नाम अस्ति, अनलः इत्यपि नाम विष्णुसहस्रनाम्नि अस्ति प्रायशः। अग्नि भी नाम है, इसलिए शुचि शुद्धि। अ, पुनः शरीरेपि अग्निः भूत्वा तत्र शुद्धं करोति। भोजनम् अशुद्धं भवति यद्यत् खादामः तत्सर्वं शरीरार्थं योग्यमेव इति नास्ति। अग्निः तत्र शुचिः करोति, यत् शुचिः अस्ति तदेव स्वीकरोति। यथा गर्भेऽपि पश्यामः खलु, शिशुः माता यत् किमपि भोजनं करोतु, माता जो कुछ भी भोजन करे, माता यद् भोजनं करोति तत्र शुद्धमेव यदस्ति तदेव बालकार्थं गच्छति। अशुद्धं सर्वं निर्गच्छति, अथवा मातुः अन्तः गच्छति, किन्तु शिशोः कृते शुद्धमेव गच्छति इति। इत्युक्ते अग्नेः तादृशः प्रभावः भवति इति। अग्निः पावकः पवमानश्च अग्नयः पुरा विशिष्टशापादुत्पन्नाः पुनर्योगगतिं गताः। इत्युक्ते पावकः अग्निः, पवमानः, पवमानः इति अपि अग्नेः नाम। शुचिरग्नि अग्नयः स्मृता पुरा। दो शुचि अग्नि है, विशिष्ट शापाद उत्पन्ना, किसी शाप से उत्पन्न है। पुनर्योग गतिम गता, फिर से योग गति को वो पा चुके हैं। एवं चित्रक वृक्षः इति एकः अस्ति। चित्रक वृक्ष को भी शुचि ऐसा कहते हैं। तत् किमस्ति? चित्रक वृक्षः नाम कः, कौन सा वृक्ष है पता नहीं। किमर्थं शुचिः उच्यते तदपि द्रष्टव्यम्। मनःशुद्धिः, वातावरणशुद्धिः, तस्य छायया शरीरशुद्धिः इत्यादि भवेदिति कारणं स्यात्। आषाढमासः इति शुचिः। तृतीयः मासः चैत्र वैशाख ज्येष्ठ आषाढ़ इति। यथा ग्रीष्म ऋतौ आगच्छति, ग्रीष्म ऋतु में आता है। यथा आषाढ़ मासे किमपि, यथा बहु आतपः तत्र भवति, बहुत ही गर्मी होता है आषाढ़ मास में। बारिश का शुरुआत होने वाला स्थिति होता है, तत्र वृष्टेः स्थितिः भवति इति शुचिः इति। किमर्थम् आषाढमासः शुचिः इति उच्यते? तत्र भागवते यदा पठनकाले आगच्छति, वर्षा ऋतोः आगमनं यदा भवति तदा किं भवति इति तत्र वदन्ति। यदा कश्चन मुनिः तपः आचरति चेत् किं भवति? तप करके तपः कृत्वा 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 कृत्वा
शरीरबलं शरीरे विद्यमान मांसखण्डाः नष्टाः भवन्ति, मांसखण्ड नष्ट हो जाते हैं। तपसा शरीरम बहु कृशम भविष्यति, शरीर बहुत ही कृश हो जाता है। इतना तप करके तपः कृत्वा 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 शरीरः कृशः भवति। सर्वेपि तत्र तत्र जानवः इत्यादि कार्यम् अधिकं न कुर्वन्ति। एक स्थिर काष्ठवद् वपुः भवति, काष्ठ जैसा, लकड़ी जैसा शरीर बन जाता है। किंचित न भ्रमति, किंचित इत न भवति। किंतु यदा तपः फलं भवति, तप के फल मिल जाता है, तपः फलं लभ्यते, तपः समाप्तिः यदा भवति, तदा शरीरं दष्टपुष्टं भवति खलु। तथैव वसंत ऋतु, ग्रीष्म ऋतु इति पर्यन्तं किं भवति, तत्र शैत्यकाले किंचित् ह्रासः भवति, ग्रीष्म ऋतौ एवं भूत्वा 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 संपूर्ण पृथिव्यां यद्यद् भवति तत्सर्वं किम उस सब को, एनर्जी को खींच लेता है पूरा। सूर्यः संपूर्णं स्वीकरोति। यथा राजा, उत्तम राजा भवति खलु, अच्छा राजा जब होता है तब सबके साथ कर लेना, करम इत्युक्ते टैक्स सदृशं किमपि स्वीकरोति पृथ्वी में। हाँ, तुमने ये जल ले लिया ना, हाँ जलम ददातु मह्यम, तुमने जल दे दो इति सर्वत्र टैक्स स्वीकरोति। अनन्तरं टैक्स स्वीकृत्य वर्षा ऋतौ किं भवति, सर्वत्र सम्यक रूपेण वितरणं करोति, टैक्स को लेकर अच्छी जगह वितरण करता है। उत्तम राजा सदृशम सह कार्यं करोति, अच्छा राजा जैसा कार्य करता है। अच्छे से टैक्स लेना, पानी को खींच लेता है, स्वीकरोति। सर्वेपि जीवाः तत्र तत्र पीडया भवन्ति। तदा करुणया सर्वेभ्यः समानरूपेण वृष्टिरूपेण किं ददाति, जलं सर्वत्र प्रसारयति, सब जगह देता है। एवं तत्र तत् भागवते एवम् आगच्छति। इत्युक्ते सूर्यः किमर्थम् आगतं, शुचिः, टैक्स भागवते, हाँ तदेव, तपः, शरीरः तपः भवति, अनन्तरम् एतद् भवति। एवम् आषाढमासः, आषाढ़ मास में संपूर्ण वर्षस्य तपः तापः भवति, सारे वर्ष का ताप उसमें रह जाता है। तदा तपसा किं भवति, तपसा कल्मषं हन्ति इति वदन्ति। तप से कल्मष को नाश करता है, तपसा कल्मषं हन्ति। अतः एव उपवासः इति उच्यते, उपवास करना चाहिए। उपवासं कुर्मः चेत् कल्मषं नास्ति, अनशनात् परं तपः इति एकं वाक्यमस्ति। अनशन से, उपवासात् परः तपः अन्यत् नास्ति किमपि। यथा न आदानं, कुछ लेना नहीं होना चाहिए। एवं एक श्लोकः भवति, जीवने यावदादानं स्यात् प्रधानं ततोऽधिकम् इति एकं श्लोकः अस्ति। जीवन में जितना हम आदान करते हैं, आदानम नाम स्वीकारः, स्यात् प्रदानम ततोऽधिकम, उससे भी अधिक प्रदान होना चाहिए। जितना हम लेते हैं उससे ज्यादा देना चाहिए, एवं तत्र जीवनं भवेत्। किंतु अस्माकं जीवनं कथं भवति, जीवने यावत् प्रदानं स्याद् आदानं ततोऽधिकम् इति। जितना हम देंगे उससे भी अधिक लेना चाहिए, एवं अस्माकं जीवनं चलति। तर्हि एतत् कथं योग्यं भवति, तर्हि अशुचिः तेनैव आयाति खलु। अशुचि इसी में आता है, जब कुछ नहीं देते हैं, सब कुछ लेते रहते हैं, अनारोग्यः तथैव भवति। किमपि न दद्मः, केवलं सेवां स्वीकुर्मः, केवल सेवा लेते रहते हैं, किसी को सेवा नहीं देते हैं, तो आलस्य आ जाता है, आलस्यं भवति, अनारोग्यं भवति इत्यादि। अशुचिः तेनैव भवति। तर्हि माघमासे तथैव तपसा कल्मषं हन्ति इति यथा भवति, तथैव सूर्यस्य आतपे न सर्वं कल्मषं नश्यति इति, शुचिः इति तदर्थं नाम स्यात्। इसीलिए उस मास का नाम शुचि ऐसा हो सकता है। किमर्थं माघमासस्य शुचिः इति नाम, अन्यत् किमपि कारणं स्यात्, अन्य भी कारण हो सकते हैं। पुनः सूर्यः इत्यपि अस्ति, सूर्य को भी, सूर्यस्यापि
एवमस्ति। ग्रीष्म ग्रौष्मः शुक्लवर्णः शुचिः इति। श्वेत वर्ण को भी शुचि कहा जाता है, व्हाइट कलर इति शुक्लवर्णः। श्रृंगार रसः इत्यपि शुचिः इति उच्यते। श्रृंगार रस को भी शुचि कहा जाता है। किमर्थं श्रृंगार रसं शुद्धम् इति उच्यते? यदा शृङ्गारः भवति, शृङ्गारः नाम शृङ्गाररसः, तत्र प्रधानतया नायक नायकी द्वयोः मध्ये भवति इत्यपि अस्ति। श्रृंगार रस दो नायक और नायकी के बीच में होता है, स्त्री पुरुषयोः तत्र भवति इति शृङ्गारः इति। किमर्थं तत् शुद्धं शुचिः इति उच्यते? एतत्तु अशुद्धमस्ति, एतत्तु वर्ज्यमस्ति इत्यपि भावः अस्ति खलु इति चेत्, तत्र यदि शृङ्गाररसः नाम केवलं अशुद्धरूपेणापि अस्ति, तदेव शृंगारः इति चिन्तयन्ति। अशुद्ध रूप से जो है उसी को श्रृंगार चिंतन करते हैं। यत् स्वाभाविकम अस्ति, स्वाभाविक पुनः शुद्ध प्रेमणा यद् भवति, शुद्ध प्रेम से जो होता है, तदेव शृंगारः इति तत्र भवति। तत् शुचिः इति उच्यते। किमर्थं? तत्तु मनसः तत्र कल्मषान् हन्ति इत्यपि अस्ति। मन के कल्मष को नाश करता है, मन शुद्धिं करोति, अथवा परमात्मा साक्षात्कारमपि करोति। सः रसः, शृङ्गाररसः बहु उत्कृष्टः भवति इति तत्र अस्ति, वदन्ति कवयः वर्णयन्ति। यथा षड्रसेषु तत्र षड्रसाः नास्ति, नवरसेषु एकमस्ति, शृङ्गार हास्य करुण रौद्र वीर भयानक बीभत्स्य अद्भुत शान्तः इति। यथा शान्तरसः अपि शुद्धिं करोति, भयः किञ्चित् विकारं जनयति, भयमपि अपेक्षते इति। सर्वेपि रसाः किञ्चित् किञ्चित् शरीरे शुद्धिं कुर्वन्ति। तत्र शृङ्गाररसः शुचिः इति उच्यते। किंतु यत्र अशुचिः अस्ति तत्तु न श्रृंगारः। यदि अशुचि दिख रहा है तो वह श्रृंगार ही नहीं है, श्रृंगारः एव नास्ति। अतः एव तत्सर्वं समाजे वर्ज्यं भवति, तस्य निंदा भवति। जिसका निंदा होता है वह अशुचि है, अशुचि ही अस्ति, तत्र श्रृंगारः नास्ति, श्रृंगार ही नहीं है। पुनः श्रृंगारः इत्यस्य किम् अस्ति? एकं सौन्दर्यवर्धक, तत्र सौन्दर्यवर्धनम् इत्यपि भवति खलु, एकं सौन्दर्यम् इत्यपि अस्ति। शृङ्गारः नाम सौन्दर्यम् इति। शृङ्गारं करोति इत्युक्ते अलङ्कारं करोति, अलङ्कार करता है। तत्र नेत्रे, नेत्रेषु किं किं लेपयन्ति? नेत्र में क्या लेपन करते हैं? काजल किं वदन्ति, संस्कृते किं वदन्ति न जानामि। काजल लेपनं कुर्वन्ति, तिलकं धारयन्ति, विविध विविध कर्णाभरणं, कंठाभरणं, कर्णाभरण को, कंठाभरण को, हस्ताभरणं, कट्याः आभरणं, नूपुरं, नूपुरौ, पुनः तत्रापि वर्णलेपनं, शरीर में वर्णलेपन होना, एवं सर्वं सर्वविध शृङ्गाराः तत्र भवन्ति, अलङ्काराः इति। तत्रापि विशिष्ट मनः परिवर्तनं, तत्र तद्दृष्ट्वैव मनसः उल्लासः वर्धते। उसको देखकर ही कोई शुद्धि बन जाता है, मनसः विकाराः विकृतयः नष्टाः भवन्ति। एकं शुद्धं वस्त्रं शृङ्गारं कृत्वा यदि परमात्मनः स्वरूपः भवति, शुद्धेन वस्त्रेण सः तिष्ठति, तत्र पीताम्बरधारी, कट्याम् आभरणं, उपरि विविधमालाः, एतत् सर्वं दृष्ट्वा किञ्चित् मनसि शुद्धिः भवति। किन्तु तदर्थं शृङ्गारः शुद्धिः इति उच्यते, शुचिः इति। पुनः ग्रौष्मः अथवा ग्रौष्मः इत्युक्ते ग्रीष्म ऋतुः इति स्यात्। शुद्धमन्त्री, शुद्धमन्त्री, अच्छा मंत्री, प्यूर मिनिस्टर इति शुद्धमन्त्री। ज्येष्ठमासः, चैत्र वैशाख ज्येष्ठमासः, ज्येष्ठमासः इत्युक्ते ग्रीष्म ऋतुः आरभ्यते, ग्रीष्म ऋतु आरंभ होता है, इसीलिए ज्येष्ठ मास को भी शुद्धि शुचि। ज्येष्ठ आषाढ़ मासः ग्रीष्म ऋतौ भवन्ति, ग्रीष्म ऋतु में होते हैं, इसलिए दोनों को शुचि कहा गया।
सौराग्निः सूर्यस्य अग्निः यद्भवति शुचिः, पावकः पवमानश्च इत्यादि अस्ति। निर्मथः पवमानः स्यात् वैद्युतः पावकस्मृतः। निर्मथः पवमानः, निर्मथः पवमानः, पवमान अग्नि कः भवति? निर्मथः, मथन द्वारा यह प्राप्यते सः पवमानः इति। यथा मथन के द्वारा जो अग्नि मिलता है, यथा एकम काष्ठम स्वीकृत्य, एक लकड़ी को लेकर दूसरे लकड़ी के ऊपर उसके मथन करते हैं, मथनं कुर्वन्ति। मथने यद् घर्षणं भवति तेन घर्षणेन अग्निः तत्र काष्ठमूले उत्पद्यते। मथन के जो संयोग भाग है वहां अग्नि उत्पन्न होता है, उसको पवमान अग्नि कहते हैं, पवमानः इति उच्यते। वैद्युतः पावक स्मृतः, वैद्युतः विद्युत द्वारा यद अग्निः लभ्यते, विद्युत से वैद्युतः लैटन् तत्र लैट्निङ्ग् इति वदन्ति, तेन यः अग्निः भवति, अथवा विविध स्वरूपाः भवन्ति अग्नि को लाने का। अग्नि वैद्युतः अग्निः पावकः इति उच्यते। वो विद्युत से मिलने वाला अग्नि को पावक कहते हैं। अग्निद्वयमपि शरीरे भवति इति अपि अस्ति, दोनों अग्नि शरीर में रहते हैं। यथा वयं गच्छामः, धावनं कुर्मः, धावन करने से, दौड़ने से कोई शरीर में गर्मी प्राप्त होता है, शरीरे उष्णता लभ्यते, सः तु पवमानः अग्निः। पावकः तत्र जठराग्निः, तत्र विद्युत यदा गंधः आयाति, किसी खाद्य पदार्थ का गंध आ जाता है, किमपि किमपि भूत्वा अग्निः उत्पद्यते, कुछ कुछ होकर स्वयं ही अग्नि उत्पन्न होकर भूख लगने लगता है, बुभुक्षा भवति, सः तु पावकाग्निः इति वक्तुं शक्नुमः, उसको पावक अग्नि कह सकते हैं। एवं अग्नि द्विविधं तत्र वदन्ति, पवमानः पावकः। शुचिस्तेषां पिता च यः, तत्र शुचि स्मृतौ स्मृतः, तेषान्तु संततावन्ये चत्वारिंशत्तु पंच च, उसके उन दोनों अग्नि के संतति 40 है। चत्वारिंशत् अग्नयः पंच, पुनः पंचचत्वारिंशत् अग्नयः, पावकः पवमानश्च श्रुतिस्तेषां पिता च यः, एते चौकान च एकोनपञ्चाशद् वह्नयः परिकीर्तिताः। एकोनपञ्चाशत् इत्युक्ते 49 अग्नि परिकीर्तित है, 49 टाइप्स ऑफ फायर अग्नि इति परिकीर्तिताः इति कौर्मे कूर्मपुराणे अस्ति, कूर्मपुराणे एवं अस्ति 12 अध्याये। सूर्यः इत्यपि शुचिः, चन्द्रः इत्यपि तपस्तापनश्चैव शुचिः सप्नाश्ववाहनः इति। तपः इति सूर्यस्य पर्यायपदानि, तपः, तापनः दूसरों को तपाता है, चैव शुचिः शुद्धिः, सप्नाश्व सप्ताश्व वाहनः 7 अश्वों के वाहन जिसका है वह सप्त अश्वः यस्य भवति सः सूर्यः शुचिः इति। इति शाम्बपुराणं, शम्भु तत्र शाम्बपुराणम् इति। चंद्रः शुक्रः ब्राह्मणः इत्यपि, चंद्र को भी शुचिः शुचिः इति उच्यते। शुक्रः, शुक्रः इति शुक्रग्रहः, शुक्रग्रह अथवा शरीरे यत् संतानोत्पत्त्यर्थं यः बिंदुः अस्ति, पुरुषेषु भवन्ति, पुरुषों में जो बिंदु रहता है उसको भी शुक्र कहते हैं। सोपि शुचिः इति शुद्ध, अतः शुचिः अस्ति तस्य यथा कथंचित प्रयोगः मास्तु, कैसे भी उपयोग न करें, तस्य सम्यक् रूपेण उपयोगं कुर्वन्तु इति वदन्ति। अस्माभिः तद्विषये ध्यानं दातव्यं। ब्राह्मणः इत्यपि वदन्ति शुचिः इति, ब्राह्मण को भी शुचि कहता है। तत्र इति केचित्। अंधकारस्य, अंधकस्य पुत्र विशेषः, अंधक के कोई पुत्र है उसका नाम शुचि है। कुकुरो भजमानश्च शुचिः कंबल बर्हिषः, कार्तिकेयः इति महाभारतम्, कार्तिकेय को भी शुचि कहा जाता है।
तत्र ब्राह्मणः शुचिः इति किमर्थम् उच्यते? ब्राह्मण को क्यों शुचि कहा जाता है? सः नित्यं तपसा स्वशरीरं स्वकल्मषं नाशनं करोति। तस्य अन्तः दैवी संपदः भवन्ति, उसके अंदर दैवी संपत् रहते हैं। हाँ, शमो दमस्तपश्चैवं, हाँ, शम दम तपा, हाँ, शांति ही आर्जवम रुजुता, जो मन में रहता है वही बाहर रहता है, वही ब्राह्मण होता है। स एव ब्राह्मणः भवति, शुद्धिः भवति। पुनः केवलं शुद्धिः नाम कीदृश शुद्धिः? तस्य वाक् शुद्धिः भवति, उसके वचन शुद्ध रहता है। इसीलिए ब्राह्मण को अध्यापन करने के लिए कहते हैं। ब्राह्मण वर्णस्य मुख्यं कर्तव्यं किमस्ति? अध्ययनम् अध्यापनम्। किंतु क्षत्रिय वर्णस्य जनेभ्यः केवलम् अध्ययनं वदन्ति, केवल अध्ययन के लिए कहते हैं, अध्यापनं तेषां नास्ति। किमर्थं? तत्र अध्यापनं क्षत्रियेण यदा क्रियते, ब्राह्मणेन यदा क्रियते, द्वयोः मध्ये एकम् अंतरं भवति, एक अंतर होता है। इसीलिए अध्यापनं ब्राह्मणस्यैव कर्तव्यम् इति वदन्ति। किमर्थं? तस्य शुद्धिः भवति, वह शुद्धि रहता है। अतः एव तत्र एवम् उच्यते। पुनः ब्राह्मणः इति शुचिः। स्त्री लिंगे यदा पश्यामः, कश्यपपत्न्या पत्न्यास्ताम्रायाः सुता, कश्यप की पत्नी ताम्रा जो है, उसकी सुता, उसकी बेटी जो है, उसको शुचि ही ऐसा नाम है। शुचि ही इति तस्य नाम। कश्यपस्य पुत्री इति, ताम्रायाः पुत्री, ताम्रा के, कश्यप और ताम्रा दोनों के पुत्री है। षट् सुताश्च महासत्त्वास्ताम्रायाः परिकीर्तिताः। सात सप षट छह सुत पुत्री हैं ताम्रा का, सब षट पुत्रयः सन्ति। शुकी श्येनी च भाषा च सुग्रीवी शुचि घृध्रिका इति। शुकी, शुकी इत्युक्ते शुक सदृशं, पैरट जैसा कुछ होगा, इसीलिए शुकः इत्युक्ते पैरट इति। तत्र श्येनी, श्येनः इत्युक्ते तत्र ईगल इति अस्ति खलु, तादृशी अस्ति शुकी श्येनी च भाषा च। भाषा इत्युक्ते तेषां वचनं तादृशं स्यात् प्रायशः। भाषा इत्युक्ते वचनं, बात्। सुग्रीवी, सुग्रीवी इत्युक्ते उत्तमं कण्ठ यस्य अस्ति, सुग्रीवी। ग्रीवा इत्युक्ते कण्ठः इति, ग्रीवी। शुचिः शुद्धिः, गृध्रिका, गृध्र इत्युक्ते गरुडः, गृध्रिका इति। एवं तत्र षट् सुताः इति। एवं किमर्थं नाम अस्ति? पुराणेषु ज्ञातव्यं, पुराणों में जानना है। वो ताम्रा का इतने यही बेटे क्यों हैं, पक्षी के जैसा क्यों कहा गया है इति गरुड़ पुराणे षष्ठ अध्याये अस्ति। गरुड़ पुराण में पुनः शुचिः इति शुक्ल गुण विशिष्टः, व्हाइट कलर, क्रीडावसाने अनुपहतः, क्रीडावसाने ते सर्वे शुचिवस्त्राः स्वलंकृताः, क्रीडावसाने ते सर्वे परस्वर्ण स्पर्शे हस्तक्षालनात् शुचिर्यथा। परस्वर्ण स्पर्शे, दूसरों के स्वर्ण को स्पर्श करने में, स्पर्श करेंगे तो हस्त को धोना है, ऐसा किमपि। दैवात् परस्त्रियं दृष्ट्वा विरमेद्यो हरिं स्मरन्। दैव से परस्त्री को ऐसा ही कोई देख लिया, परस्त्री को देखना नहीं चाहिए। परस्त्रियं न द्रष्टव्यम् इति। इत्युक्ते कस्यचन पत्नी अस्ति, तस्य यथा लक्ष्मणः वदति खलु, अहं केवलं नूपुरौ जानामि, सीता का नूपुर जानता हूँ, उसके कंठाभरण में नहीं जानता हूँ, क्योंकि मैंने देखा ही नहीं सिर उठाकर। यथा सुग्रीवस्य स्थाने, सुग्रीव के जगह में सीता ने जब रावण अपहरण करके जा रहा था, तब उसके आभरणों को फेंका था, तब लक्ष्मण ने नूपुर को देखकर पहचान लिया, मैं यही जानता हूँ, केवल इसको नहीं जानता हूँ, बाकी आभरण को नहीं जानता हूँ, यह सीता की है। एवं सह वदति
नूपुरम प्रतिजानीहि, नूपुर को ही मैं जानता हूँ। एवं परस्त्री दर्शनम न कर्तव्यम, यदि अकस्मात दृश्यते परस्त्रियम तदा शुचि ही कथम भवति, तब शुद्धि कैसा होता है। परस्त्रियम दृष्ट्वा विरमेद्यो हरिम स्मरन, हरि को स्मरण करके उसका विराम करना है। स्पृष्ट्वा परसुवर्णंच हस्त प्रक्षालनात् शुचि, पर सुवर्ण को स्पर्श करेंगे तो हाथ धोकर शुचि शुचि होता है। इत्युक्ते अन्येषां सुवर्णं स्पृष्ट्वा मम कः अशुचिः भवति, मेरे अंदर क्या अशुचि आ जाता है। अवश्यम अशुचि ही भवति, अवश्य अशुचि कोई ना कोई होता है। अतः एव वदन्ति हस्त प्रक्षालनं करोतु इति। इति ब्रह्मवैवर्ते पुराणे। पुनः शुचि इति विषये बहु नियमाः सन्ति। बहिः कुत्रापि गत्वा आगच्छति चेत् पाद प्रक्षालनं कृत्वा गृहं प्रविशतु, पाद प्रक्षालनं करके घर के प्रवेश करो। पुनः तत्रापि शुचयः भवन्ति, अशौचादिकं भवति, अशौचादि निर्देशं कुर्वन्ति, अशौचादिक निर्देशन हमारे यहाँ किया जाता है। तत्र तत्र जात जाता शौच, मृता शौच, रजस्वला शौच इति त्रयस्य विषये वदन्ति। तीनों के विषय में कहते हैं। जात मृत रजस्वला शौच, ऐसा तीन होते हैं। स्त्रियाणाम मासे मासे यद् भवति तत् रजस्वला शौचम इति। तत्र किंचित अशुचि ही भवति, कुछ अशुचि होता है। किमर्थम अशुचि ही, यत् जीव कणाः भवन्ति संतानोत्पत्त्यर्थम तेषाम उत्पत्ति ही भवति, संतान के लिए वो उत्पन्न हुए रहते हैं। शरीरस्य अंतः स्त्रीणाम संतान के लिए कुछ जीव कण उत्पन्न हुए रहते हैं। तेषाम इच्छा भवति तत् सफलम भवेदिति, मैं सफल बनकर केवि कोई एक जीव को मैं जन्म दूं, ऐसे इच्छा से वो कण आते हैं। ते कणाः आगच्छन्ति, किंतु तदर्थम यत् शुक्रम अपेक्षते, शुक्राणु अपेक्षते, तन्न लभ्यते, वह शुक्राणु नहीं मिलता है, इसीलिए वह सारे नष्ट होकर पूरे बाहर निकल जाते हैं। तर्हि तादृश नाशः तत्र भवति खलु। अतः तत्र अशुचिः भवति इति ऋषिमुनीनां तत्र दर्शनमस्ति। वह दर्शन है, वयं न जानीमः। तत् नष्टमस्ति चेत् अस्माकम् अन्तः कः अशुचिः, हमारे अंदर क्या अशुचि आया है, हम नहीं पहचान सकते हैं। किंतु पुनः कश्चन स्वपरिवारजनः कश्चन मृतः चेत् मृता शौचः इति वदन्ति। यथा अस्माकं संबंधः बहु भवति, उनके शरीर अलग है, मेरा शरीर अलग है, फिर भी द्वयोः शरीरं भिन्नमस्ति चेदपि कश्चन मनसः लिंक भवति, मन के लिंक होता है, नाड़ी संबंधः भवति, नाड़ी के कोई संबंध रहता है। तदर्थं सः मरणं प्राप्तवान् चेदपि, चेत् दूरे अस्ति चेदपि, सः अमेरिका मध्ये कश्चन पिता मरणं प्राप्तवान्, पुत्रः भारतदेशे अस्ति चेदपि पुत्रस्य अशुचिः भवति, पुत्र के अशुचि होता है। अतः अशौचं मृता शौचः इति उच्यते उसको। पुनः जाता शौचः, यदा जन्म भवति कस्यचन बालकस्य, तर्हि मातुः शरीरे बहवः धातवः नष्टाः भवन्ति, बहुत सारे धातुएं नष्ट हो जाते हैं, बहवः मांसखण्डाः नष्टाः भवन्ति। तर्हि जाता शौचं, पुनः बहु एतद् भवति। तर्हि एतत् त्रयम् अशौचं, तदर्थं शुद्धिः कथं करणीयम् इत्यपि। पुनः नेत्रेण मलविसर्जनं पश्यामः चेत् नेत्र धोना है, नहीं तो नेत्र में अशुद्धि, नेत्रेषु अशुद्धिः आगच्छति। नेत्रस्य क्रमशः शक्तिः क्षीणं भवति मलविसर्जनं पश्यामः चेत्। अतः शीघ्रं नेत्रं मलविसर्जनं दृष्टं चेत् शुचिः कर्तुं नेत्रस्य प्रक्षालनं कर्तव्यं, पुनः मङ्गलद्रव्यस्य दर्शनं कर्तव्यम् इति वदन्ति। एवमेवं बहवः विषयाः सन्ति। भोजनस्य शुद्धिः, उच्छिष्टं किञ्चिदपि न भवेत् इति। नित्यं शुचिः, यदि आचारविचारं पश्यामः चेत् भारतीयं प्रतिक्षणं शुचिः इति उच्यते। प्रतिक्षण शुचि कहा जाता है। हर दिन स्नान करो, नित्यं स्नानं करोतु। तत्रापि किमपि अशुचिः भवति चेत् पुनः स्नानं करोतु। क्रोधः आगच्छति चेत् शीघ्रं स्नानं कर्तव्यम् इति वदन्ति। इतना क्रोध आ गया तो
जल्दी क्रोध आने के बाद स्नान करके आ जाओ, स्नानं करोतु इति वदन्ति, तत्र किञ्चित् शुचिः भवति इति। पुनः एवम् आचरणादिकम् अस्ति, सर्वेपि बार बार स्नान करो, बार बार किमपि इत्युक्ते शरीरं निरन्तरम् अशुचिः सुलभतया भवति। अभी शुद्ध किया, अभी अशुचि बन गया, अधुना शुद्धं कृतम्, अधुनैव अशुद्धं जातम्। एवं भवति चेत् वयं वारं वारं यदा शुद्धं कुर्मः, शरीरस्य विषये वैराग्यं भवति। ये कैसा शरीर है, ये तो बार बार अशुद्ध होता ही रहता है। इस शरीर को लेकर मैं कितना हम खुद को श्रेष्ठ, हम श्रेष्ठ, मैं तो पवित्र हूँ, ऐसा ऐसा भावनाएं जो होते हैं, वो सब नष्ट होकर शरीरस्य विषये घृणा आगच्छति। पुनः परमतत्त्वस्य विषये प्रीतिः तथैव वर्धते इति। एतादृश शुचित्वस्य विषये बहु ध्यानम् अस्माभिः दत्तं, किन्तु आधुनिकभारते सर्वेपि अज्ञानेन सर्वत्र नदीम् अशुद्धं कुर्वन्ति, नदी को अशुद्ध करते हैं, मंदिराणि अशुद्धानि कुर्वन्ति, मंदिरों को अशुद्ध करते हैं। यथा एतत् सर्वम् अशुद्धमस्ति, तथैव मनः अपि अशुद्धः अस्ति। मन अशुद्ध है तो बाहर भी अशुद्धि, बाहर शुद्धि है तो मन भी शुद्धि, एवं भवति। तर्हि शुचिः इति विषये अधिकमस्ति। इतोपि किं चर्चयामः, और क्या चर्चा करें, बहुत कुछ है। शुद्धि एतस्य विषये एव मासपर्यन्तं चिन्तयितुं शक्यते, महीनों तक शुद्धि के बारे में ही चिंतन कर सकते हैं। तर्हि शुचिः परमात्मनः नाम, अतः एव सर्वेपि इच्छन्ति शुद्धिं, इसीलिए शुद्धि को सब लोग चाहते हैं। मह्यं गॉड नेवर एक्सिस्ट इति वदन्ति, तर्हि क्लीनलेस नेवर एक्सिस्ट इति वक्तुं शक्यते वा? अथवा भगवान को मुझे पाना नहीं है, मुझे तो अच्छे से जीना है। तर्हि अच्छे से जीना, शुद्धिना शुद्ध जीवनं कर्तव्यम, शुद्ध जीवन करना है, ये भी भगवान की इच्छा ही है ना। मम वर्तमानो वर्तन्ते मनुष्याः पार्थ सर्वशः इति भगवद गीता वचनम। कोई भी किसी का भी कोई कुछ भी करने की इच्छा रखें, किसी भी देवता का वो पूजा करे, भूत की पूजा करे, भूतानां कस्यापि पूजां केपि किमपि कुर्वन्तु, किंतु मम वर्तमानो वर्तन्ते मनुष्याः पार्थ सर्वशः, अंतिम में मेरे ही मार्ग में वो सब लोग चल रहे हैं, मुझे ही पाने की इच्छा रख रहे हैं। एवं पार्थाय कृष्णः उपदिशति, शुचिः सा एव अस्ति, तम कह न इच्छति, कौन नहीं इच्छा करता है। तर्हि अस्माकम् अन्तः शुचिः भवेत्, शरीरं शुद्धं भवेत्, मनःशुद्धिः भवेत्। कर्ण पुनः कदाचित् दक्षिणकर्ण में गंगा निवास करती, दक्षिणकर्णे गंगा निवसति इति वदन्ति। तर्हि किमपि अशुद्धमस्ति चेत्, अशुद्धि हो गया तो पूजा समये किंचित् किमपि अशुद्धिः जातं चेत् दक्षिणकर्णं स्पृष्ट्वा शुद्धिं भावयन्ति, दक्षिण कान को स्पर्श करके शुद्ध हो गया, ऐसा भावना होता है। क्योंकि दक्षिणकर्णेनैव वेदश्रवणं भवति, ज्ञानं प्राप्यते इति, ज्ञान की वचन सुनाई देता है दक्षिण कर्ण से, इसीलिए वह गंगा के स्थान है, गंगा स्थानम अस्ति। इसीलिए ही गंगा जन्हु महर्षि के कान से वो बाहर निकलती है, मुखाद उदरं गच्छति गंगा नदी, कर्णात् बहिरागच्छति। जो ज्ञान गंगा है वो कान से बाहर निकलती है, इसलिए तत्र कर्णः तत्र शुद्धिः इति उच्यते। कर्ण को स्पर्श करके शुद्धि करते हैं। एवं बहु अस्ति शुचिः इति विषये चर्चां कुर्मः चेत्, किन्तु एतत् सर्वं नष्टं भारते, अथवा संपूर्ण जगति नष्टं, दुनिया में नष्ट है। कहीं कहीं राजभवनं शुद्धं भवति, किंतु दुनिया सब अशुद्ध है, शरीरम पूर्णम अशुद्धम अस्ति, किंतु ललाट के छोटा सा भाग शुद्ध कर लिया तो मैं शुद्ध हूं, ऐसा कह नहीं सकते हैं। राजभवनस्य व्याप्तिः कियदस्ति, एक पार्लिमेंट शुद्ध हो गया तो उस पार्लिमेंट का व्याप्ति कितना है, संपूर्ण जगति तस्य कार्यं भवति चेत तदेव केवलं शुद्धमस्ति, संपूर्ण जगत अशुद्धमस्ति चेत तत्स शुद्धि ही न उच्यते। मैं केवल भाल धुलता हूँ, शरीर सब कुछ
गन्दा रहे तो चलेगा, एतत्तु शुद्धिः नास्ति। तथैव एयरपोर्ट् हो अथवा किमपि बहु बृहत् बृहत् प्रेक्षणीय स्थानं भवतु, किं शुद्धं भवति, कितना शुद्ध रहता है, दृष्ट्वा आनंदः भवति। यदि गृहम् आगच्छामः चेत्, घर आएंगे तो सारे आनंद नष्ट हो जाते हैं। सर्वेपि शुद्धयः नष्टाः भवन्ति, पीडाः सर्वत्र भवन्ति। अतः ये आधुनिक रूपेण यत् शुद्धिः इति उच्यते, जिसको शुद्धि कहते हैं, जिसको देखकर दीवार साफ है, फर्श साफ है, सब कुछ साफ है, केवलम तदा शुद्धि ही नास्ति, केवल उतना ही शुद्धि नहीं है, उससे भी बढ़कर शुद्धि है। तथापि शुद्धि अस्ति। भारतीयाः एतत् सर्वं ज्ञात्वा अग्रे गन्तव्यं। नहीं तो किं कथं जातं, भारत देशेपि अशुद्धिः सर्वत्र दृश्यते। भारत देश में अभी अशुद्ध कर देते हैं। मंदिराणि अशुद्धानि, मनः अशुद्धं, गृहम् अशुद्धं, गृह जनाः, संबंधाः अशुद्धाः, संबंध जो जो संबंध करते हैं वो अशुद्ध संबंध है। एवमस्ति स्थितिः। अतः ज्ञातव्यमस्ति। भवतु, अधुना मम वचनम् अत्र विरमामि। किमपि वक्तव्यमस्ति वा? क्षम्यताम् भगवान् शुचिः अस्ति, अशुचि न भवति, यत् अशुद्धं कुर्वन् आवश्यकं भवति। हम वक्तुं न ज्ञातम्। यदि भगवान अहं शुचिः अस्ति, यदि शुचिः अस्ति, भगवान शुद्ध है तो आम्, अशुचि अपि न भवति, यत् हाँ शुद्धम् आम् हाँ, कर्तुम् अपेक्षितो भवति, जो शुद्ध आवश्यकता भवति। है, शब्दं न श्रूयते। अशुचिः कथं भवति? यदि भगवान विश्वम् इति उच्यते, विश्वं शुद्धमस्ति, तर्हि आम् अशुद्धम् इति कथं जातम् एतत्? हाँ, यदि जलम शुद्धम इति वदन्ति, जल को शुद्ध शुद्धम इति वदन्ति, तर्हि जलम अशुद्धम इति, जलम परमात्मा जलम इति वदन्ति, तो परमात्मा अशुचि बन गया, अशुद्धम जातः इति। एवं कथम इति, एतद् विषये श्वः चर्चां कुर्मः। इस विषय में अस्तु। कल चर्चा करेंगे। अवश्यम एतत् तो चर्चितव्यमस्ति। भवतु, अधुना समापयामि। भगवान शुद्ध है तो कैसे वो अशुद्ध बन जाता है, विश्व शुद्ध है तो कैसे शुद्ध बनता है, एतत्तु सत्यम्। अस्तु, समापयामि। श्रीकृष्णार्पणमस्तु। धन्यवादः। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। श्रीकृष्णार्पणमस्तु।